Thanks माता जी। ये माता जी शोभा मल्ली माता जी है। आप नाम पूछ रहे हैं प्रभु जी, तो उनका एक मिनट में ब्रह्म संहिता कहाँ पे है? निकाला, अभी निकाला। Yes, some pictorial form, view. एक सभी को बताना चाहते हैं प्रभु, आप सब देख सकते हैं ना स्क्रीन को? नहीं तो मेरे पास है, मैं बाहर बोल दूंगी प्रभु, नो प्रॉब्लम। हाँ, एक मैं डिस्प्ले कर रहा हूँ माता जी, रीडिंग मोड। यस, स्क्रीन दिख रहा है ना माता जी, प्रतीक्षा माता जी सभी को? हाँ दिख रहा है। माता जी। यस प्रभु। हाँ, अनम्यूट हो गए थे आप, म्यूट हो गए थे। यस प्रभु, हरे कृष्णा सब भक्तों को, हरे कृष्णा। मैं अभी ब्रह्म संहिता ध्यान करने वाली हूँ। हरे कृष्णा। श्री ब्रह्म संहिता पंचम अध्याय। ईश्वरः परमः कृष्णः सच्चिदानंद विग्रहः अनादिरादिर्गोविन्द सर्वकारणकारणम् चिन्तामणि प्रकर सद्मसुकल्पवृक्षा लक्षावृतेषु सुरभीरभिपालयन्तं लक्ष्मी सहस्रशत संभ्रम सेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। वेणुं क्वणन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दरागं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलसद्मनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। पन्थास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानं सोऽप्यस्त्यप्रपदसीम्य विचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयायदन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषाः सूक्तैर्यमेव निगमप्रथितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरस प्रतिभाभिधाभिः ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनच्छुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णस्वयं समभवत् परमपुमान्यो गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटीश्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्म निष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। माया हि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयवेदवितायमाना सत्त्वावलम्बि परसत्त्वमिशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसत्मतया मनस्सु यप्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधाम सुतेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। सृष्टि स्थिति प्रलय साधन शक्ति रेखा छायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा दधि विकार विशेषयोगात् संजायते न हि ततः पृथगस्ति हेतोः यं शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। दीपाचिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतु समानधर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। यः कारणार्णवजले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि, गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकनिःश्वसितकालमथावलम्ब्य। जीवन्ति लोमविलजा जगदण्डनाथाः। विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। भास्वान्यताश्मशकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्मा एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणामसमये सगणाधिराजः विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्मही गगनमम्बुमरुद्दिशश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। धर्मोतपापनिचय श्रुतयस्तपांसि ब्रह्मादिकीटपतगावदयश्च जीवः यद्दत्तमात्रविभव प्रकटप्रभाव गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। यस्त्वेन्द्रगोपमथवेन्द्राहो स्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निद्रहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः संचिन्त्य तस्य सदृशीं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। श्रियः कान्ताः कान्तः परमपुरुषः कल्पतरवो द्रुमा भूमिश्चिन्तामणिगणमयी तोयममृतं कथागानं नाट्यं गमनम् अपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि तदा स्वाध्यामपि च स यत्र क्षीराब्धि स्रवति सुरभिश्च सुमहान् निमेषार्धाख्यो वा व्रजति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहं ह्यहो लोकम् इति यं विदन्तस्ते सन्तः क्षितिविरलचाराः कतिपये गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। गोविन्दमादिपुरुषं तमहं भजामि। कृष्णार्पणमस्तु। हरे कृष्णा हरे कृष्णा हरी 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 बोल माता जी, बहुत बहुत धन्यवाद माता जी। आपको भी बहुत बहुत धन्यवाद। ये अब मुझे ये सदावकाश मिला ना। अरे नहीं माता जी, आप आए हैं। सब लोग कक्षा में माता जी को हरी बोल 3 बार बोलना है हमको। माता जी को स्वागत, कितना अच्छा गाए हैं। देखो माता जी जुड़ जाते हैं जब हम लोग एक शुद्ध भक्त जब भजन करते हैं, कीर्तन करते हैं, दिल से जब वो गाते हैं, दिल को टच होता है, वो भक्ति डेफिनेटली जाग जाते हैं। सब लोग अनम्यूट कीजिए। हरी बोल हरी बोल हरी बोल हरी हरी बोल हरी बोल हरी हरे कृष्णा प्रभु। हरे कृष्णा प्रभु जी। माता जी आपने बहुत ही अच्छा सुनाया, माता जी हमें भी सिखा दीजिए ऐसे। ठीक है माता जी। माता जी के दर्शन हो जाए तो बड़ा आनंद आ जाए, दर्शन हो जाए माता जी के, बड़े आनंद आ जाए। हरे कृष्णा। प्रभु एक मिनट, इसका रिकॉर्डिंग मिल जाएगा हम लोग को ग्रुप में तो बहुत अच्छा रहेगा प्रभु जी। हाँ हाँ। हरे कृष्णा प्रभु, हरे कृष्णा सबको। हरे कृष्णा। हरी बोल, आपके दर्शन हो गए। हरे कृष्णा। प्रभु मेरे तो आप सबके यहाँ ये जो ब्रह्म संहिता चांट करके मुझे भगवान की दर्शन हो गई। मैं पूरा जो ब्रह्म संहिता चांट किया ना, पूरा आंख बंद करके वो भगवान की जो लोटस फीट है ना, उसी को देख रही थी। हरी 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 हरी। चेतन प्रभु बहुत खुशी हुई आपसे मिलके और आपका क्लास सुन के। मैं भी क्लास करूंगी। अच्छा माता जी कभी भी चाहिए तो आपको भजन भी कर सकते हो कभी भी ऐसे। यस डेफिनेटली, आप ऐसा ही माता जी, हम लोग अभी सीख रहे हैं, भक्ति में प्रगति कर रहे हैं। आप जैसे लोगों से संपर्क में रहेंगे तो और क्या करेंगे, डेफिनेटली भक्ति में और प्रगति होगी। हम लोगों को भी नहीं आ रहा है डेफिनेटली माता जी, आप ऐसे कभी कभी आप आके एक एक भजन जो भी है आप डेफिनेटली आप करते जाइए माता जी। बहुत अच्छा लगा माता जी, बहुत दिल से बोला ना, बहुत खुश हो गया जैसे ही आप बोले you have accepted, yes I will come बोलते कि नहीं, आधी हिम्मत आ गई। हाँ माता जी बोल दिए। Thanks a lot. कब मुझे ये अवकाश मिल जाएगा चांट करने को। माता जी नहीं, माता जी हरी हरी। चलो हरी बोल, हरी बोल, हरे कृष्णा सुनील प्रभु सब लोग। जय माता जी। हरे कृष्णा। हरे बोल माता जी, हरे कृष्णा। हरे कृष्णा, हरे माता जी, हरे कृष्णा माता जी, हरे कृष्णा, हरे कृष्णा प्रभु जी, हरे कृष्णा। कोई आज के अध्याय के लेके कोई डाउट है तो एक मिनट में रिकॉर्डिंग रोक देता हूँ।